ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविधये वासिष्ठाय नमो नमः। वैकुण्ठे च प्रयाग च तथा बदरिकाश्रमे इदं विष्णुर्विचक्रमे त्रेधा सन्निदधे पदम्। तैरेव सहितैः सर्वे मुनिर्वेदमुखान्वितैः कार्तिकेऽहं करिष्यामि प्रातः स्नानं जनार्दनम्। प्रीत्यर्थं तव देवेश दामोदर मया सह ध्यात्वाहं त्वं च देवेश जले अस्मिन् स्नातुमुदुतः। तव प्रसादात् पापं मे।